च ज्योतिष्टोमात्मने कनिष्ठिकाभ्याम् नमः। शिवतराय च सर्वकृत्वात्मने करतलकरपृष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च दर्शपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च निरूढपशुबन्धात्मने कवचाय हुम्। नमः शिवाय च ज्योतिष्टोमात्मने नेत्रत्रयाय वौषट्। शिवतराय च सर्वकृत्वात्मने हस्ताय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम् आपाताळनभस्तरान्तभुवन ब्रह्माण्डमाभिस्फुर।